श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 98तमः सर्गः। हन्यमाने बले तूर्णम् अन्योन्यं ते महामृधे सरसीव महाघर्मे सोपक्षीणे बभूवतुः। स्वबलस्य निघातेन विरूपाक्षवधेन च बभूवद्विगुणं क्रुद्धः रावणो राक्षसाधिपः। प्रक्षीणन्तु बलं दृष्ट्वा वध्यमानं वलीमुखैः बभूवास्यव्यथा युद्धे प्रेक्ष्य दैवविपर्ययम्। उवाच च समीपस्थं महोदरमरिन्दमम्। अस्मिन् काले महाबाहो जयाशा त्वयि मे स्थिता। जहि शत्रुचमूं वीरा दर्शयाद्य पराक्रमम्। भर्तृपिण्डस्य कालोऽयं निर्देष्टुं साधु युध्यताम्। एवमुक्तस्तथेत्युक्त्वा राक्षसेन्द्रो महोदरः प्रविवेशारिसेनां तां पतंग इव पावकम्। ततः स कदनं चक्रे वानराणां महाबलः। भर्तृवाक्येन तेजस्वी स्वेन वीर्येण चोदितः। वानराश्च महासत्त्वाः प्रगृह्य विपुलाः शिलाः प्रविश्यारिबलं भीमं जघ्नुस्ते रजनीचरान्। महोदरस्तु संक्रुद्धः शरैः काञ्चनभूषणैः चिच्छेद पाणिपादोरून् वानराणां महाहवे। ततस्ते वानराः सर्वे राक्षसैरर्दिता भृशं। दिशो दश द्रुताः केचित् सुग्रीवमाश्रिताः। प्रभग्नां समरे दृष्ट्वा वानराणां महाचमूम् अभिदुद्राव सुग्रीवः महोदरमनन्तरम्। प्रगृह्य विपुलां घोरां महीधरसमां शिलां चिक्षेप च महातेजाः तद्वधाय हरीश्वरः। तामापतन्तीं सहसा शिलां दृष्ट्वा महोदरः असम्भ्रान्तस्ततो बाणैः निर्बिभेद दुरासदाम्। रक्षसा तेन बाणौघैः निकृत्ता सा सहस्रधा। निपपातशिला भूमौ गृध्रचक्रमिवाकुलम्। तां तु भिन्नां शिलां दृष्ट्वा सुग्रीवः क्रोधमूर्च्छितः सालम् उत्पाट्य चिक्षेप राक्षसे रणमूर्धनि। शरैश्च विददारैनं शूरः परपुरञ्जयः। स ददर्श ततः क्रुद्धः परिघं पतितं भुवि। आविध्यतु सतं दीप्तं परिघं तस्य दर्शयन्। परिघाग्रेण वेगेन जघानास्य हयोत्तमान्। तस्माद्धतः याद्वीरः सोऽवप्लुत्य
दैत्यमहारथात् गदां जग्राह संक्रुद्धः राक्षसोऽथ महोदरः। गदापरिघहस्तौ तौ युधि वीरौ समीयतुः नर्दन्तौ गोवृषप्रख्यौ घनाविव सविद्युतौ। ततः क्रुद्धो गदां तस्मै चिक्षेपरजनीचरः ज्वलन्तीं भास्कराभासां सुग्रीवाय महोदरः। गदां तां सुमहाघोराम् आपतन्तीं महाबलः सुग्रीवो रोषतां राक्षः समुद्यम्य महाहवे आजघान गदां तस्य परिघेण हरीश्वरः। पपात स गदोद्भिन्नः परिघस्तस्य भूतले ततो जग्राह तेजस्वी सुग्रीवो वसुधातलात् आयसं मुसलं घोरं सर्वतो हेमभूषितम्। सतमुद्यम्य चिक्षेप सोऽप्यन्यां व्याक्षिपद्गदां भिन्नावन्योन्यमासाद्य पेततुर्धरणीतले। ततो भग्नप्रहरणौ मुष्टिभ्यां तौ समीयतुः तेजोबलसमाविष्टौ दीप्ताविवहुताशनौ। जघ्नतुस्तौ तदान्योन्यं नेदतुश्च पुनः पुनः तलैश्चान्योन्यमाहत्य पेततुर्धरणीतले। उत्पेततुस्ततस्तूर्णं जघ्नतुश्च परस्परं भुजैश्चिक्षिपतुर्वीरौ अन्योन्यम् अपराजितौ। जग्मतुस्तौ श्रमं वीरौ बाहुयुद्धे परन्तपौ। आजहार ततः खड्गम् अदूरपरिवर्तिनं राक्षसश्चर्मणा सार्धं महावेगो महोदरः। तथैव च महाखड्गं चर्मणा पतितं सः जग्राह वानरश्रेष्ठः सुग्रीवो वेगवत्तरः। तौ तु रोषपरीताङ्गौ नर्दन्तौ अभ्यधावताम् उद्यतासीरणे हृष्टौ युधि शस्त्रविशारदौ। दक्षिणं मण्डलं चोभौ सुतूर्णं सम्परीयतुः अन्योन्यम् अभिसंक्रुद्धौ जये प्रणिहितावुभौ। स तु शूरो महावेगः वीर्यश्लाघी महोदरः महाचर्मणितं खड्गं पातयामास दुर्मतिः। लग्नम् उत्कर्षतः खड्गं खड्गेन कपिकुञ्जरः जहारसशिरस्त्राणं कुण्डलोपहितं शिरः। निकृत्तशिरसस्तस्य पतितस्य महीतले तद्बलं राक्षसेन्द्रस्य दृष्ट्वा तत्र न तिष्ठते। हत्वा तं वानरैः सार्धं ननादमुदितो हरिः चुक्रोध च दशग्रीवः बभौ हृष्टश्च राघवः।
विषण्णवदनाः सर्वे राक्षसा दीनचेतसः विद्रवन्ति ततः सर्वे भयवित्रस्तचेतसः महोदरं तं विनिपात्य भूमौ महागिरेः कीर्णमिवैकदेशम् सूर्यात्मजस्तत्र रराजलक्ष्म्या सूर्यः स्वतेजोभिरिवाप्रधृष्यः अथ विजयमवाप्य वानरेन्द्रः समरमुखे सुरयक्षसिद्धसङ्घैः अवनितलगतैश्च भूतसङ्घैः हर्षसमाकुलितैः स्तुतो महात्मा इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 98तमः सर्गः।